नमो मित्राणि एन्3आर् ब्लागर्स् प्रति स्वागतम्। अद्य एकं महत्त्वपूर्णं शुभदिनम् अस्ति, तच्च रथसप्तमी। रथसप्तमी महत्त्वपूर्णं पर्व अस्ति। इदं पर्व माघमासे शुक्लपक्षे सप्तमी तिथौ आचर्यते। अयं दिवसः सूर्यजयन्ती इत्यपि प्रसिद्धः। शास्त्रेषु उक्तं यत् सूर्यदेवः अस्मिन् दिने सप्ताश्वयुक्तेन दिव्यरथेन यात्रायाः आरम्भं करोति इति। एते सप्ताश्वाः सप्तवर्णान् सप्तदिवसान् च सूचयन्ति। रथसप्तमी दिनात् उत्तरायणस्य पूर्णारम्भः भवति। अतः एषः दिवसः प्रकाशस्य, ऊर्जायाः, नवजीवनस्य च प्रतीकः भवति। अस्मिन् शुभदिने प्रातःकाले समुत्थाय सूर्यदेवाय अर्घ्यदानं करणीयम् अस्ति। एतेन आरोग्यं, बलं, दीर्घायुः च लभ्यते। रथसप्तमी प्रकृतेः, प्रकाशस्य, जीवनस्य च महत्त्वं स्मारयति। सूर्यदेवस्य कृपया अस्माकं जीवनं सदैव तेजस्वी, आरोग्यं, सुखमयं च भवतु इति प्रार्थयामहे। सर्वेभ्यः रथसप्तमी दिन शुभाशयाः।